हरिकेशायोपवीतने पुष्टाणां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनय क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो क्षैर्घोषाय क्रन्दयते पद्दीनां पतये नमो नमः कृत्स्नवीताय धावते सत्वनां पतये नमः नमः सहमानाय दिव्याधिन व्याधिनीनां पतये नमो नमः कृकुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघांसभ्यो उष्णतां पतये नमो नमो सिमद्भ्यो रक्तञ्चरभ्यः प्रकृन्दानां पतये नमो नमो उष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो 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 नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः उदारेभ्यः कर्मारेभ्यश्च वो नमो पुञ्जिष्टेभ्यो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च स्वीत्याय च नमः सुषेणाय च सुखाय च नमः सूराय च वभिन्दते च नमो वर्मिणे च वरुधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च वास्तुपाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्ते नमस्य कट्याय च प्रपाह्याय च नमः इरिण्याय च प्रमुख्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्थये च नमो गोष्ठ्याय च कृत्याय च नमस्तल्प्याय च देव्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च वेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च ॐ शेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणिने नमः ॐ खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ सिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः याज्ञलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः वनस्पति रुद्राय नीलग्रीवाय मङ्गलम् श्री मेधादक्षिणामूर्तिस्वामिने नमो नमः आनन्दकर्पूरसुन्दर रुद्राय नीलग्रीवाय मङ्गलम् श्री मेधादक्षिणामूर्तिस्वामिने नमो नमः आनन्दकर्पूरसुन्दर दिव्यमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमर्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्ममान्
ऊर्ध्वमूर्धवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः सागरकारां समर्पयामि पुनः पूजानि च करिष्ये అందరూ కూడా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం శ్రీమేధ దక్షిణామూర్తి స్వామి దేవత యత్పూజితం మయా దేవ పరిపూర్ణం తథస్తుతే